ओम नारायणः परं ब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम् अस्मद्गुरुभ्यो नमः हरिः ओम। सर्वेषां सुप्रभातम्। प्रतिदिनं सप्तवादनतः अष्टवादनं यावत् इयं कथा प्रचलिष्यति इति विदितचरमेव। अतः प्रतिदिनमपि वयं भगवत्स्मरणं कृत्वा तदनन्तरं भागवत कथां श्रोष्यामः। अद्यापि तथा आचरितं। ह्यः अस्माभिः मङ्गलश्लोके कथं वा उपनिषत्सारः, ब्रह्मसूत्रसारः, गायत्री मन्त्रार्थः, हयग्रीवविद्यासारः इति सर्वमपि उपनिक्षिप्तम् इति दृष्टम्। तत्र प्राचीनानि व्याख्यानानि भवन्ति, ते स्वसम्प्रदायानुसारं भागवतस्य तात्पर्यं व्याख्यातुं प्रयत्नं कुर्वन्ति। भागवतमिति यथा ह्यस्तना गुरुभिः उक्तं, विदुषां भागवते परीक्षा इति, विद्यावतां भागवते परीक्षा। तर्हि प्रायः चिन्तयन्ति यत् यदि बहु ज्ञानमिति कोऽपि वदति, पण्डितः इति आत्मानं कथयति प्रथयति च, तस्य परीक्षा भागवते भवति। यदि सः भागवतं सम्यक् जानीयात् सः पण्डितः। यतः भागवतं कष्टं, तत्र शैली कठिना, भागवतस्य अर्थः गम्भीरः इत्यादिकं मत्वा ते वदन्ति विद्यावतां भागवते परीक्षा इति भागवतस्य श्लोकानां गाम्भीर्यकारणात् इति। परन्तु विद्यावतां भागवते परीक्षा इति तस्य अर्थः ज्ञानस्य भागवते परीक्षा, अर्थात् एकस्य कस्यचित् पुरुषस्य ज्ञानं यथार्थज्ञानम् उत न इति परीक्षा कर्तव्या चेत् भागवते कर्तव्या। यतः यथार्थं ज्ञानं भक्तौ पर्यवस्यति, तस्य पर्यवसानं तावत् भक्तौ, अतः भागवते परीक्षा। यदि कश्चन वदेत् अहं परमभक्तः, मम परमज्ञानमस्ति, परन्तु विश्वे सर्वत्र दृह्येत्, विश्वे सर्वत्र सः कुप्येत्, तर्हि तस्य ज्ञानं ज्ञानमेव न। अतः ज्ञानस्य परीक्षा भागवते भवति इत्युक्ते सर्वं भगवन्मयम् इति सः जानाति चेत् तस्य ज्ञानं यथार्थम्। सर्वत्र समबुद्धिं सः दर्शयति चेत् तस्य ज्ञानं यथार्थम्। अनया दिशा भागवते विद्यावतां परीक्षा भवति इति अपरः अर्थः। अद्य वयं किञ्चित् मङ्गलश्लोकं पुनश्च दृष्ट्वा ततः अग्रे कथां प्रविशामः। प्रथम मङ्गलश्लोके तावत् अस्माभिः दृष्टं यत् जन्माद्यस्य यतोऽन्वयात्तश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्म मुदाय आदिकवे मुह्यन्ति यत् सूरयः तेजो वारिमृदां विनिमयः यत्र त्रिसर्गः मृषा अथवा अमृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। अत्र ब्रह्म इति यदस्ति तदेव भगवच्छब्दवाच्यम्, अर्थात् भगवान् इत्युक्ते किं तत्? तत् एकदा अनुमानेन ज्ञातुं शक्यम्, अन्यदा श्रुत्या ज्ञातुं शक्यम्। अनुमानेन कथम् इत्युक्ते गौतममहर्षिणा न्यायशास्त्रे शेषवत् अनुमानं दर्शितम्, कार्यात् कारणस्य अनुमानम्। जगदिदं सर्वं कार्यम् एतस्य कर्तृरूपेण यत् ज्ञेयमस्ति तद् ब्रह्म, तदेव भगवत् शब्दवाच्यम्। अतः आदौ दर्शितं जन्माद्यस्य यतः इति। पुनश्च तत् कीदृशं? तत् सर्वज्ञम्, अर्थात् अभिज्ञः इति शब्देन
तद् ब्रह्म सर्वज्ञम् इति दर्शितम्। पुनः किं दर्शितम्? तद् ब्रह्म स्वप्रकाशम् इति, तदेव स्वराट् शब्देन दर्शितम्। पुनश्च तस्मात् ब्रह्मणः वेदाः विस्तारिताः। ब्रह्म स्वयं वेदम् अधिगतवान्। तस्मात् भगवतः परमेश्वरस्य ब्रह्मणः सकाशात् तदपि दर्शितं। तेने ब्रह्म मुदा य आदिकवये। परन्तु अत्यन्तं पंडिताश्च तस्मिन् विषये मुह्यन्ति, अर्थात् मोहम् आप्नुवन्ति इति च दर्शितम्। मुह्यन्ति यत् सूरयः, सूरयः नाम पंडिताः, तर्हि विद्वद्वराश्च यस्मिन् विषये मोहं प्राप्नुवन्ति तद् ब्रह्म इति च दर्शितम्। पुनः तद् ब्रह्म सर्वस्यापि जगतः आभासस्य आधारः इति तेजोवारिमृदां यथा विनिमयो यत्र त्रिसर्गः मृषा अमृषा इति दर्शितम्। सः धाम्ना स्वेन सदा निरस्तकुहकम्, अर्थात् सर्वदा ऋजु सत्यरूपी यत् ब्रह्म तत् स्वतेजसा सर्वत्र वर्तते, तत् सत्यम्, अर्थात् त्रिकाल अबाधितम्, कालत्रयेऽपि यदस्ति तत् सत्यम्, तदेव परमसत्यं ब्रह्म, तदेव वयं ध्यायामः, अर्थात् ध्यायेम इति, परन्तु तस्य वैदिकं रूपं धीमहि इति। एवं रीत्या प्रथमश्लोके भगवतः स्मरणं कृतं, मङ्गलाचरणं च विहितम्। तदनन्तरं धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। किं वदति पश्यन्तु। धर्मः प्रोज्झितकैतवः अत्र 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 भागवते धर्मः, धर्मस्यैव प्रतिपादनं सर्वत्र। यतः धर्म संस्थापनार्थाय संभवामि युगे युगे इति स्वयं भगवान् धर्म संस्थापनमित्येव प्रयोजनं पुरतः उपनिधाय अवतारं गृहीतवान् खलु। अतः धर्मः इत्येव प्रथमं प्रयोजनं। धर्मः कः इत्युक्ते यथा मीमांसा शास्त्रे भाष्ये उच्यते, धर्मः सः यः पुरुषं निःश्रेयसेन अभियुनक्ति संयुनक्ति इति, अर्थात यत् अस्मान् निःश्रेयसेन योजयति तत् सः धर्मः। यतो अभ्युदय निःश्रेयस सिद्धिः स धर्मः इति वैशेषिक सूत्रम्। तर्हि धर्मस्य स्वरूपं प्रयोजनं किम् इत्युक्ते यत् अस्मान् परम श्रेयसा योजयति सः धर्मः। परमश्रेयः किम्? कोऽपि वदेत् मम कृते अर्थः परमश्रेयः, धनम् अर्जयामि। अपरः वदेत् अहं न धनं सम्पादयामि, परन्तु अहं धनस्य व्ययं करोमि, तद् मम कृते परमं श्रेयः। परन्तु वस्तुतः ज्ञानमपि परमश्रेयः इति केचन मन्यन्ते। एवं सर्वेषु तादृशेषु विकल्पेषु सत्सु परमं श्रेयः किम् इति जिज्ञासा सहजा। तत्र परमं श्रेयस्तावत् भगवद्भक्तिः इति भागवत संप्रदायः। अतः धर्मः इति भगवद्भक्तिः। तेन कारणेन संपूर्णे अस्मिन् भागवते भागवत धर्माः प्रतिपादिताः। तत्र तत्र बहुत्र भागवत धर्माः प्रतिपादिताः। अर्थात् भगवता सह भवितुम् अस्माभिः के धर्माः ज्ञातव्याः, के धर्माः अनुष्ठेयाः इति तत्सर्वं भागवते प्रोक्तम्। उद्धवगीतासु तथा प्राचीन बर्हि कथायाम् अन्यत्र यथा ध्रुवेण प्रतिपादिताः, प्रह्लादेन प्रतिपादिताः, तत्र सर्वत्र ते भागवत धर्माः। भागवत ग्रन्थस्य अन्ते
तयेव धर्माः प्रतिपादिताः अन्तिम 12 स्कन्धे। एवं संपूर्णं भागवतं धर्म प्रतिपादकं। स च धर्मः भागवत धर्मः। अतः धर्मः प्रोज्झित कैतवः इति। कैतव कितवता कैतवम् इति दम्भः दम्भः। प्रोज्झित कैतवः त्यक्त दम्भः। अर्थात अत्र धर्मः सरलः। अत्र कैतवं नास्ति, कापट्यं नास्ति, दम्भः नास्ति। तादृशः धर्मः अत्र प्रतिपादितः। परमः धर्मः, साधारण धर्मः, परमः धर्मः। साधारण धर्मः अन्यो भवेन्नाम परमो धर्मस्तावत् भागवत धर्मः। सर्वोपि भगवतः उपस्थितिम् अनुभवेत् स धर्मः परमो धर्मः। कीदृशां निर्मत्सराणां सतां। मत्सरः इत्युक्ते परोत्कर्षस्य असहनं। मत्सरः इति को गुणः? वस्तुतः दोषः, परन्तु सः अन्येषाम् उत्कर्षस्य असहनं। वयं जीवने पश्यामः, अन्ये अस्मदपेक्षया अग्रे गच्छन्ति चेत् एकं ज्वलनं भवति शरीरे, तत्र तत्र ज्वलनं भवति। कदाचित् उदरे भवति, कदाचित् वक्षस्थले भवति, तत् ज्वलनं भवति। उदरे भवति चेत् एसिडिटी, वक्षस्थले भवति चेत् हार्ट अटैक इति एवं मत्सरः। तर्हि निर्मत्सराणां, ये मात्सर्यं नानुभवन्ति, निर्गतः मत्सरः येभ्यः ते निर्मत्सराः, ते के? सन्तः। अतः निर्मत्सराणां सतां यः परमः धर्मः प्रोज्झित कैतवः सः अत्र दर्शितः। अत्र वेद्यं किमस्ति? वेद्यं नाम ज्ञातव्यं। वेद्यं वास्तवम्। अत्र अत्र यत् ज्ञातव्यं वेद्यं तद् वास्तवम्। वास्तवम् इत्युक्ते वस्तुनः इदं वास्तवम्। किमपि वस्तु भवति, तद् गतं, तत् सम्बद्धं, तद् आश्रितं, सर्वं वास्तवम्। तर्हि वास्तवं ज्ञातव्यं। वास्तवं ज्ञातव्यं चेत् वस्तु ज्ञातव्यं। यथा दाशरथिः इत्युक्ते दशरथस्य पुत्रः। यः दशरथं न जानाति सः दाशरथिमपि न जानाति। तथा वास्तवं ज्ञातव्यम् इत्युक्ते प्रथमं वस्तु ज्ञातव्यं। पश्यन्तु, तदेव अत्र दर्शितं। वेद्यं वास्तवम्। अत्र वस्तु वस्तु किं? शिवदं। वस्तु शिवदं तापत्रयोन्मूलनं। वस्तु किमस्ति? शिवदं। शिवं ददाति। शिवं मंगलं भद्रं भविकं शर्म शात सुखानि च। कोशे शिवशब्दस्य अयमर्थः मंगलं शुभं। शिवदं इत्युक्ते मंगलकरं। तर्हि मंगलकरं वस्तु तदेव भगवान् इति सर्वमंगलस्थानं। सर्वाणि मंगलानि यत्र तिष्ठन्ति, यद् आश्रितानि भवन्ति, तदेव भगवत् शब्दवाच्यं, तदेव भागवतम्। अतः तद् ज्ञातव्यं। वस्तु वस्तु शिवदं तापत्रय उन्मूलनम् इति त्रयम्। पश्यन्तु, भगवता व्यासेन कथं तद् रहस्यमत्र उपनिक्षिप्तं। किमुक्तम् अत्र? वस्तु इति शब्देन वसति इति वस्तु। अतः सत्, वस्तु नाम सत्। शिवदम् इति चित्। तापत्रय उन्मूलनम् इति आनन्दः। अतः सच्चिदानन्दम् इति ब्रह्मणः यल्लक्षणम् अस्ति, स्वरूपलक्षणं, तत् शब्दत्रयेण अत्र दर्शितं। तापत्रय इत्युक्ते त्रयः तापाः। वस्तुतः त्रयः तापा एव तापत्रयम्। के ते त्रयः?
इत्युक्ते आध्यात्मिक आदिभौतिक आदिदैविक रूपतापाः दुःखत्रयाभिघातात् जिज्ञासा तदपघातके हेतौ इति सांख्यकारिक आरम्भः। अतः तापत्रयं नाम शारीरक मानसिक दैविक भौतिक दुःखः दुःखानि एव तापाः इति तद् उन्मीलनं तदा उन्मूलनं भवति अर्थात् तद् उत्पाट्य क्षिपति तत् आनन्दरूपं ब्रह्म। अतः अत्र वस्तु किमस्ति इत्युक्ते ब्रह्म तत् कीदृशं सच्चिदानन्दरूपं तदेव अत्र वेद्यं। परन्तु वेद्यं वास्तवम् इत्युक्तं खलु। हाँ, यदि वस्तु ब्रह्म वास्तवम् इत्युक्ते सपरिकरं ब्रह्म वास्तवम् इत्युक्ते ब्रह्म तत् सम्बद्धं सर्वं किं तत् अत्र वास्तवम् इति शब्देन वास्तवी माया वास्तवं जगत् वास्तवं कर्म वास्तवी लीला। यतः भागवतस्य अन्ते कथ्यते लौकिकी व्यावहारिकी इति लीलेयं द्विविधा प्रोक्ता। लीला द्विविधा भवति भगवतः एका व्यावहारिकी लीला अपरा पारमार्थिकी इति। अतः लौकिकी पारमार्थिकी अथवा व्यावहारिकी पारमार्थिकी इति लीला। तर्हि संपूर्ण सृष्टिः लौकिकी लीला। वैकुंठे स्वरूपे या लीला भवति सा पारमार्थिकी इति भागवत संप्रदायः। तद् पुरतो निधाय अस्माभिः अत्र द्रष्टव्यं यत् वेद्यं वास्तवम् इत्युक्ते भगवतः अर्थात् वस्तुनः या लीला भवति यत् कर्म भवति यद् आचरितं भवति तत् सर्वं वेद्यम्। अन्यथा भगवतः स्वरूप अवगमन अभावे अस्माकं भगवत् प्रीतिः कथम् उदीयात्। भगवत् प्रीत्यभावे अस्माकं निःश्रेयसं कथं वा भवेत् पुरुषार्थः कथं वा सिद्ध्येत् इति। अस्माकं भारतीय संस्कृतौ पुरुषार्थः इत्युक्ते पुरुषेण अर्थ्यते पुरुषस्य अर्थः इति। कः इत्युक्ते अर्थकामौ इति केचन धर्म मोक्षौ योजयित्वा चतुर्विध पुरुषार्थः इति भारतीय संप्रदायः। पृथिव्याः कस्मिन्नपि प्रदेशे एवं पुरुषार्थ चतुष्टयं नास्ति। केवलं भारतीय संस्कृतेः औन्नत्यमेतत् यत् अर्थः कामः इति द्वयं सर्वत्र भवति। सर्वेपि किञ्चित् धनम् अर्जयन्ति अर्जितं धनं स्वकामनापूर्त्यै उपयुञ्जते। परन्तु अर्थस्य प्राप्तिः कथं करणीया कामनापूर्तिः कथं करणीया इति द्वयं धर्म मोक्षाभ्यां योजयित्वा कथितम्। अतः धर्मः मोक्षः इति द्वयं न भवति चेत् अर्थकामयोः स्वकीय पुरुषार्थता नास्ति। अतः तयोः पुरुषार्थता तदैव यदा तौ धर्म मोक्षाभ्यां सहितौ। अतः वदति धर्म अर्थ काम मोक्षाः पुरुषार्थाः इति। अत्र सः धर्मः तद्वेद्यम् उभयमपि दर्शितं। वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् इति एकेन शब्देन। अपरञ्च एतेन एवं ज्ञायते यत् अयमेव सर्वेषां सम्प्रदायः किम् इत्युक्ते मायाम् अनिर्वचनीयां वदन्ति केवलाद्वैतिनः भगवतः शक्तिं कथयन्ति अपरे। अतः मायापि सत्या इति श्रीधर संप्रदायः। अतः केचन तं शुद्धाद्वैत संप्रदायिनं वदन्ति। भगवतः कर्म अनन्तरं जन्म अर्थात् अवतार स्वरूपं तत्सर्वं ज्ञातव्यम्। अत एव भगवद्गीतासु जन्म कर्म च मे वेद्यमिति तत्वतः वेद्यं। जन्म इति अवतारः कर्म इति अवतार लीला तद्वयं ज्ञातव्यम्। अतः अत्र भागवतम् आरब्धम्। एतद् अवतार
प्रयोजनम् अवतार स्वरूपं लीलाः इत्यादि सर्वम् अत्र बोध्यते। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषिभिस्तत्क्षणात् इति अपरः श्लोकः। किमत्र श्रीमद्भागवते महामुनिकृते वेदव्यासमुनिना कृते अस्मिन् श्रीमद्भागवते किं वा परैः अर्थात् एतस्मिन् सति इति सति सप्तम्यां श्रीमद्भागवते महामुनिकृते अत्र सति किं वा परैः परैः इति वेदादिभिः शास्त्रैः सर्वैः किं प्रयोजनम् इति। यतः ईश्वरः ईश्वरः इति ईश इति धातोः निष्पन्नः शब्दः किं बोधयति? ईश्वरः इति सर्वप्रभुः सर्वपालकः सर्वनियन्ता सर्वान्तर्यामी इति। सः ईश्वरः सद्यः अर्थात् तत्क्षणे हृदये अवरुध्यते अर्थात् सः तत्र निरुध्यते। यः शृणोति ईश्वरस्य विषये तस्मिन् क्षणे ईश्वरः तस्य हृदयं प्रविश्य कर्णाभ्यां हृदयं प्रविश्य शमलं दुनोति इति भागवते अन्यत्र कथ्यते। यः ईश्वरस्य विषये शृणोति तस्मिन् क्षणे ईश्वरः तस्य हृदयं प्रविश्य तत्रैव स्थिरवासं करोति इति। सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिः इत्युक्ते श्रोतुम् उत्सुकैः श्रोतुकामैः इति। श्रोतुकामैः ईश्वरः हृदये अवरुध्यते तत्क्षणात् सद्यः इति। एवं शीघ्रं दर्शितं शीघ्रता दर्शिता इति भागवतस्य माहात्म्यं कथितम्। निगमकल्पतरोर्गलितं फलं शुकमुखात् अमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः इति वदति। निगमकल्पतरोः गलितं फलं निगम इति वेदः। निगम वेद एव कल्पतरुः। कल्पतरुः इति कामनापूर्तिं कुर्वाणः वृक्षविशेषः स्वर्गे भवति इति वदन्ति। कल्पतरुः वेद एव कल्पतरुः। यतः इष्टप्राप्तिम् अनिष्टपरिहारञ्च यः बोधयति खलु सः अलौकिकम् उपायं दर्शयति स वेदः। अतः वेदः निगमः इति कल्पतरुः। निगमकल्पतरोः गलितं फलं तत् पतितं फलम् अर्थात् वेदादेव निसृतम् एतद् भागवतं फलं। पुनः शुकमुखात् यदा फलं भवति तस्य यदि शुकः किञ्चित् दशनं कृत्वा किञ्चित् त्यजति तद् इतोपि रुचिकरं भवति इति वदन्ति जगति। तदा शुकमुखात् अमृतद्रव संमितं या संयुतम् इत्युक्ते वेदात् आगतं नारायणः स्वयं ब्रह्मणे बोधितवान्। ब्रह्मा नारदं बोधितवान्। एवं नारदात् व्यासमहर्षि सकाशात् शुकमहर्षि एवं इदं भागवतं सम्प्राप्तं खलु। तत्र शुकमहर्षिः पितृसकाशादेव भागवतं पठितवान् अधीतवान्। अतः अन्ते 12 स्कन्धस्य अन्ते एकस्मिन् श्लोके एतत् कथितं यत् कथमयं सम्प्रदायः भागवतसम्प्रदायः आगतः इति। अतः शुकमुखात् यदा शुकमहर्षिः 16 वर्षीयः स्वयं भागवतम् अनुभूय परीक्षित् महाराजाय उपदिष्टवान् तदा शुकमुखात् अमृतद्रव संयुतम् अमृतद्रवम् अत्र पुनः आगतं। तद् पिबत एतादृशं भागवतं रसं पिबत भागवतं रसं रसो वै सः रसं हेवायं लब्ध्वा
आनंदी भवति इति तैत्तिरीय उपनिषत्। रसः इति भगवान्, रसः इति सर्व आनंद विशेषाणां मूलं, सः रसः। रसं ह्येव अयं लब्ध्वा, अयमिति जीवः लब्ध्वा आनंदी भवति, यतः तस्यैव मात्राम् उपजीवन्ति भूतानि सर्वाणि इति उपनिषत्। अतः अस्मासु सर्वेष्वपि यः कश्चन आनंद विशेषः भवति तस्य मूलं ब्रह्म, भगवान्, ईश्वरः। अतः भागवतं रसं पिबता इत्युक्ते भागवत ग्रन्थे कथा माध्यमेन, अवतार माध्यमेन श्रीकृष्णस्य पूर्ण अवतारस्य यत् दर्शितं तत् सर्वं भागवतं रसं। भागवतं रसं पिबता अर्थात् आस्वदता इति। आलयं लयपर्यन्तं, लयपर्यन्तम् इति केवलं मृत्युपर्यन्तं न। अस्माकं लयः ब्रह्मवेद ब्रह्मैव भवति इति तत्रैव वस्तुतः। तर्हि लयपर्यन्तम् आ इति लय शब्देन सह आलयम्, आसमुद्रक्षितीशानाम्, आनाकरथवर्त्मनाम्, आजन्मशुद्धानाम् इति रघुवंशस्य आरम्भश्लोकेषु आ जन्म, आ समुद्र तथा आलयम् इत्युक्ते लयपर्यन्तम् अस्माकं मोक्षपर्यन्तं भागवतं, भागवतः रसः पेयः इति अत्र उपदेशः। पिबत भागवतं रसमालयं मुहुः, पुनः पुनः मुहुः, अहो भुवि, यतः स्वयं स्वर्गं त्यक्त्वा इदम् अमृतं भुवं प्राप्तम्। अतः भूमौ अस्माकमेव समीपे यदि भागवतं रसं लभ्यते तर्हि तत् पिबता, निस्संकोचं पिबता इति वदति। मुहुः अहो भुवि, रसिका भुवि भावुकाः, रसिकाः रसज्ञाः अर्थात ये भक्तिरसं जानन्ति, अनुभवन्ति, ते रसिकाः। ते कथं भावुकाः, भवितुं च समर्थाः। तर्हि भवन्तः रसं जानन्ति, रसं च सम्यक् भावयितुं शक्नुवन्ति। अतः यदि द्वयमस्ति, रसं जानन्ति, रसं भावयितुं शक्नुवन्ति, तर्हि पिबता। इदानीं पुनः किमर्थं तत्र संकोचः इति अनया रीत्या एवम् उक्त्वा इदानीं कथारम्भः। कथारम्भे नैमिषारण्ये भगवतः अनिमिषस्य क्षेत्रे सर्वे शौनकादि महर्षयः एकं सत्रं, दीर्घसत्रं कुर्वन्तः आसन्। दीर्घं सत्रम् आसत अर्थात् सत्रं कुर्वन्तः आसन्। यत्र आस्ते, आसते इति धातुप्रयोगो भवति तत्र सत्रमित्येव, सत्रम् आसते इत्येव। अन्यथा तु यजते, यजेत इत्यादि शब्दैः यागः कथ्यते। सत्रं स्वर्गाय लोकाय सहस्रसमम् आसत, दीर्घसत्रम्, अतः सहस्रसमं सत्रम् आसत। एकं दीर्घं सत्रं कुर्वन्तः आसन्। कति वर्षाणां? सहस्रसमं, समाः नाम वर्षाणि, सहस्रसमं नाम शतवर्षाणां सत्रं कुर्वन्तः आसन्। वस्तुतः एकः यजमानः कथं वा सहस्रवर्षाणां यज्ञं कुर्यात्? सः संकल्पं करोति, सः तु त्यजति देहं। कालान्तरे सहस्रवर्षानन्तरं कोऽपि फलं प्राप्नुयात्, यतः यागारम्भः अधुना, यागसमाप्तिः सहस्रवर्षानन्तरं। तर्हि कथम् अत्र संगतिः इत्युक्ते मीमांसाशास्त्रे तद्विषये चर्चा कृता। शबरस्वामी भाष्येपि वर्तते यत् सहस्रवर्षाणि इत्युक्ते को अर्थः? अस्माकं वर्षाणि उत मासाः उत दिनानि इति सः विचारः कृतः। अतः सहस्रमासाः इत्येव अर्थः इति तत्र दर्श्यते। तदा एकदा मुनयः प्रातः अग्नीन् हुत्वा, हुताग्नयः भूत्वा, तदनन्तरं यदा सूतमहर्षिः
एकत्र सुखम् आसीनः तम् उपगम्य आदरात् इदं पप्रच्छुः। तं सूतमहर्षिम् आदरेण एतत् पृष्टवन्तः। के शौनकादि महर्षयः कं सूतमहर्षिं कदा यदा सः प्रातःकाले आहिताग्निर्भूत्वा अग्नीन् हुत्वा यदा आगतः तदा सुखम् आसीनं तं शौनकादि महर्षयः एवं पृष्टवन्तः। हे भगवन्, त्वया खलु पुराणानि सेतिहासानि आख्यातानि अधीतानि च धर्मशास्त्राणि तान्यपि अनि एवं सर्वाणि अधीतानि आख्यातानि च यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूत परापरविदो विदुः वेत्तत्वं सौम्य तत्सर्वं तत्त्वतः तदनुग्रहात्। हे सूत महर्षे, एतत् सर्वं भवता अधीतं धर्मशास्त्राणि सेतिहासं सर्वं सेतिहासानि पुराणानि सर्वम् अधीतं तेषाम् अर्थात् भगवतः बादरायणस्य कृपया एतत् सर्वं तत्त्वतः ज्ञातमपि। इदानीं वेत्तत्वं सौम्य तत्सर्वं तत्त्वतः तदनुग्रहात् अर्थात् गुरुः यदा समर्थः गुरु अनुग्रहात् तत्त्वतः शिष्यः सर्वं ज्ञातुं शक्नोति। ब्रूयुः स्निग्धस्य शिष्यस्य गुरवः गुह्यमपि उत इति अत्र एक सुभाषितमपि दत्तं यत् स्निग्धस्य शिष्यस्य यदा शिष्यः अत्यन्तं स्निग्धः नाम स्नेहपात्रं तदा गुरवः गुह्यमपि ब्रूयुः अर्थात् रहस्यमपि वदन्ति अन्यथा ते गोपायन्ति, परन्तु यदा सः प्रियतमः शिष्यः तर्हि सर्वं कथयन्ति। एवं भवान् वेदव्यास महर्षेः शुश्रूषां कृतवान् वरीवस्यां कृतवान् ततः वेदव्यास महर्षि कृपया सर्वाणि पुराणानि सेतिहासानि धर्मशास्त्राणि अधीतवान्। तर्हि पुंसाम् एकान्ततः श्रेयः यत् नः शंसितुम् अर्हसि इति प्रथमः प्रश्नः। अत्र अर्थात् परम्परायां सम्प्रदाये एवम् उच्यते यत् प्रथमे स्कन्धे तत्रापि विशिष्य प्रथमे अध्याये शौनकादि महर्षिभिः 6 प्रश्नाः पृष्टाः। एतेषां प्रश्नानाम् उत्तरमेव भागवतम्। प्रथमः प्रश्नः अयम् पुंसाम् एकान्ततः श्रेयः इति तन्न शंसितुम् अर्हसि इत्युक्तं खलु। अयं प्रथमः प्रश्नः केषां शौनकादि मुनीनां कं प्रति सूतमहर्षिं प्रति। कः सः प्रश्नः पुंसाम् अर्थात् सर्वेषां पुरुषाणां व्यक्तीनां जीवानां कृते निःश्रेयसं यत् अत्यन्तं हितकरं नितरां श्रेयः निःश्रेयसम् इति यत् अत्यन्तं हितकरं एकान्ततः निःश्रेयसम् अर्थात् पुनः अन्यत् नास्ति एतदेव तत् किम् इति प्रथमः प्रश्नः। पुनः अग्रेपि प्रश्नाः आगच्छन्ति यथा अवतार प्रयोजनम् इति द्वितीयः प्रश्नः तस्य कर्माण्यपि तथा तृतीयः प्रश्नः च अवतार कथा अपि इति चतुर्थः प्रश्नः कृष्णावतार चरितम् इति पंचमः प्रश्नः धर्मः कं शरणं गतः इति षष्ठः प्रश्नः। अस्य अध्यायस्य अन्ते अयं प्रश्नः पृष्टः। तत्र प्रथमः प्रश्नस्तावत् एवं तैः पृष्टः यत् सूतमहर्षे पुंसाम् एकान्ततः श्रेयः किम् तत् अस्मान् नः शंसितुम् अर्हसि त्वं कथयितुम् अर्हसि इति तैः पृष्टम्। किमर्थं नाम प्रायेण कलियुगे अल्पायुषः सर्वेषाम् आयुः कियत् अधिकाधिकं शतम् अतएव वदति यः कश्चित् चिरञ्जीवति वर्षशतं जीवति इति वर्षशतं। तत्रापि मध्ये मध्ये भगवतः अनुग्रहेण कोरोना इत्यादिकम् आगच्छति चेत्
तन्मध्ये एव गतम् आयुः। अतः आयुः इति दीर्घम् इति वदति चेत् यावत् जीवति तावदेव चिरमिति मन्तव्यम्। अतः अत्र प्रायेण अल्पायुषः सर्वे कलौ अस्मिन् युगे जनाः, ततोपि मन्दाः सुमन्दमतयः, मन्दाः प्रायः बुद्धिहीनाः, मन्दमतयः, मन्दभाग्याः, एतत् सर्वम् अस्माकमेव बायोडेटा। तर्हि प्रायः कलियुगे जनाः कीदृशाः भवन्ति इत्युक्ते प्रायः कलियुगे बायोडेटा इति एतादृश श्लोकं स्वीकृत्य गच्छामश्चेत् सर्वे अवगच्छन्ति, ओ भवान् कलियुगे जातः, कृतयुगे न इति सर्वे ज्ञातुं शक्नुवन्ति। प्रायः मन्दमतयः सर्वे, मन्दभाग्याः, उपद्रुताः। एवं वयं भूरीणि भूरि कर्माणि श्रोतव्यानि विभागशः। अतः साधो अत्र यत् सारं समुद्गृह्य मनीषया ब्रूहि भद्राय भूतानां येनात्मा संप्रसीदति। सूत जानासि भद्रन्ते भगवान् सात्वतां पतिः देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया तन्नः शुश्रूषमाणस्य मानानाम् अर्हसि अंग अनुवर्णितुम्। आगतः प्रश्नः आगतः, वदति प्रथमं निःश्रेयसं किं? सर्वेषां जीवानां कृते जीवने यत् अत्यन्तं हितकरं तत् प्रथमं। तदनन्तरम् उक्तं खलु तत्र अवतार प्रयोजनं किं, द्वितीयमपि उक्तं। तथा अवतारः जातश्चेत् अवतार कर्माणि कानि, पुनः अवतार कथाः काः, कृष्णावतार चरितं, पुनः स्वां काष्ठाम् अधुना उपेते धर्मः कं शरणं गतः इति, धर्मः कं शरणं गतः इति षष्ठः प्रश्नः। एतत् क्रमेण अस्माभिः ज्ञातव्यं, क्रमेण गन्तव्यं। तर्हि ते उक्तवन्तः, हे भगवन् एतत् सर्वम् इदानीम् अस्मान् वद, शंसितुम् अर्हसि। किमर्थम्? अत्र एलिजिबिलिटी का अस्ति सूतस्य? यतः साक्षात् व्यासमहर्षेः सकाशात् सर्वम् अधीतं। ब्रूयुः स्निग्धस्य शिष्यस्य गुरवः गुह्यमप्युत इत्युक्तं खलु। अतः सरहस्यं सर्वम् अधीतम्। इदानीं तत् सर्वं ज्ञातुं कः समर्थः इत्युक्ते सूतमहर्षिः। अतः शौनकादि महर्षयः सूतमहर्षिं पृच्छन्ति, अस्माकं परमं प्रयोजनं, परमं निःश्रेयसम् अस्मान् वद इति। किमर्थं नाम सद्यः पुनन्ति उपस्पृष्टाः स्वर्धुन्यः, धुनि आपो अनुसेवया, स्वर्धुनी इत्युक्ते गंगा, स्वर्गंगा, स्वर्गंगायाः आपः अनुसेवया सद्यः पुनन्ति, उपस्पृष्टापि पुनन्ति। गंगा जलं स्पृष्टं चेदपि पुनाति खलु, पावयति खलु। तथा को वा भगवतस्तस्य पुण्यश्लोकेड्य कर्मणः शुद्धिकामो न शृणुयात् वदति। यदि आत्मनः शुद्धिमिच्छति तर्हि गंगाजलं स्पृशति खलु। तर्हि आत्मनः सर्वविध शुद्धिं यदि कामयेत तर्हि भगवतः कथाः स्पृश इत्युक्ते शृणु, तेन आत्मशुद्धिर्भवति। तर्हि आत्मशुद्धिर्नामैव मोक्षः। अतः भवति यतः यशः कलिमलापहं तस्य नाम महद्यशः इति उपनिषत्। तस्य भगवतः यशः इति भगवतः, अस्माकं न। वयं चिन्तयामः एतत् प्राप्तं तत् प्राप्तं, परन्तु भगवतः यशसः पुरतः अस्माकं यशः कियत्? अस्मिन् जन्मनि एतावत्, गतजन्मनि एतावत् न जानीमः, अग्रिमजन्मनि न जानीमः, परन्तु एतावत्। तर्हि भगवतः यश एव यशः। तद् यशः कलिमल अपहम्। अपहं नाम अपघातकं, नाशकं। कलिमल अपहम् इत्युक्ते कलिमलानां निवारकं, नाशकं। तस्य कर्माण्युदाराणि परिगीतानि सूरिभिः। सर्वे आಳ್वार् भवतु, सूरदास, तुलसीदास, मीराबाई इति वा भवतु,
सर्वे सूरयः तस्य कर्माणि उदाराणि परिगीतानि। अर्थात भगवतः उदाराणि कर्माणि कानि तानि इत्युक्ते सृष्टिः, स्थितिः, पालनं, पोषणम्, ऊतयः यथा अग्रे आगच्छति दशमस्य विशुद्ध्यर्थं नवानामिह वर्णनम् इति। तत्र अत्र सर्गो विसर्गश्च स्थानं पोषणमूतयः इति वदति। तत्र मन्वन्तरानुचरितं मुक्तिः इति सर्वम् आसीत्। आश्रयः, मुक्तिर्हित्वा अन्यथा भावं स्वरूपेण व्यवस्थितिः इति अग्रे उच्यते। एतत् सर्वं यद् आश्रित्य तिष्ठति स भगवान् श्रीकृष्णः। अतः तस्य कर्माणि उदाराणि, अत्यन्तम् अद्भुतानि, उत्कृष्टानि, एते सर्वे सूरयः गायन्ति। वयं श्रद्धालवः, अस्माकं श्रद्धा अस्ति, तर्हि ब्रूहि नः श्रद्दधानानां लीलया दधतः कथाः। तर्हि यः एतत् ध्वनि नास्ति। किम् अभवत्? प्रायः अन्तर्जालसमस्या अस्ति, निमिषद्वयात् आगच्छन्तु महोदय। पेन्ना महोदय दूरभाषां करोतु। करोमि महोदय। अन्तर्जालसमस्या अस्ति महोदयानाम्, आगच्छन्ति निमिषद्वयात्। दूरवाणीं कृतवती। अस्तु अस्तु, प्रतीक्ष।
मनसि षट् प्रश्नाः पृष्टाः, एतेषाम् उत्तराणि वस्तुतः 4 उत्तराणि द्वितीय दृश्यन्ते, ततः अग्रे क्रमेण सर्व उत्तराणि लभ्यन्ते। एवं शौनकादि महर्षयः पृच्छन्ति। तदनन्तरम् इदानीं कथारम्भः। तत्र सूतमहर्षिः द्वितीये अध्याये आरम्भं करोति। तत्र वदति, प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकार आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि इति प्रथमं मङ्गलाचरणं करोति। सूतमहर्षिः प्रथमं महता आदरेण श्रद्धया च वेदव्यासमहर्षिं स्मरति, तदनन्तरं शुकमहर्षिं स्मरति। यं अपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव इति शुकमहर्षेः रूपम्। तथा यस्वानुभावम् अखिलश्रुतिसारमेकं दीपम् अति संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुम् उपयामि गुरुं मुनीनां नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयम् उदीरयेत् इति मङ्गलाचरणम्। इदानीं शुकमहर्षेः व्यासमहर्षेश्च ध्यानं कृत्वा सूतः आरम्भं करोति। वदति, सवै पुंसां परो धर्मो यतो भक्तिरधोक्षजे। प्रथम प्रश्नस्य उत्तरं दत्तम्। वदति, पुरुषाणाम् अर्थात् जीवानां कृते परमधर्मः कः इत्युक्ते अधोक्षजे भक्तिः। अधोक्षजः इति श्रीकृष्णः। तस्मिन् भगवति श्रीकृष्णे भक्तिः अहैतुकी अर्थात् कामना रहिता। यतः सर्वेपि भक्तिं कुर्वन्ति समये समये, एषा सामयिकी भक्तिः। यथा परीक्षा दिने, यथा अस्वास्थ्ये कोरोना संकटे सर्वेपि भक्ता भवन्ति। यतः मृत्युः यदि द्वारि उपस्थितः तर्हि सर्वेषामपि भक्तिः स्वयमेव जागर्ति। परन्तु अहेतुकी अप्रतिहता भवति चेत् भक्तिः यया आत्मा संप्रसीदति, तया भक्त्या आत्मा सम्यक् प्रसीदति इति वदति। अतः वासुदेवे भगवति भक्तियोगः प्रयोजितः जनयति आशु वैराग्यं ज्ञानञ्च यत् अहैतुकम् इति। अर्थात यदि भगवति वासुदेवे एतादृशी भक्तिः क्रियते, वस्तुतः सहजा भक्तिरिति ज्ञानेश्वर संप्रदायः, एषा सहज स्थितिः, तर्हि एतया भक्त्या एव अग्रे वैराग्यं ज्ञानञ्च जन्यते इति। धर्मः स्वनुष्ठितः पुंसां विश्वक्सेन कथासु यः नोत्पादयेद् यदि रतिं श्रम एव हि केवलम्। तर्हि धर्मः अनुष्ठितः स्यात्, परन्तु यदि तस्मात् धर्मात् नारायणे भगवति श्रीकृष्णे भक्तिर्न भवति तर्हि कृतं सर्वं श्रमाय भवति। अतः पुंसां परमो धर्मः कः इत्युक्ते भगवति वासुदेवे श्रीकृष्णे भक्तिः। एवम् उक्त्वा अग्रे गत्वा स्वनुष्ठितस्य धर्मस्य संसिद्धिर् हरितोषणम्। सूतः कथं भक्तिः परमो धर्मः इति दर्शयति। वदति, वस्तुतः सम्यक् अनुष्ठितस्य धर्मस्य संसिद्धिः इति वस्तुतः सिद्धिर्जाता इति कुतः ज्ञायते? वदति, हरितोषणम्। श्रीहरि नारायणस्य तोषणमेव। यदि भगवान् नारायणः प्रसन्नः तर्हि चिन्तयतु यत् भवता कृतस्य धर्मस्य
सिद्धिर्जाता इति। अतः सर्वैः सह श्रीकृष्णः भगवान् नारायणः भक्त्या सेव्यः। शृण्वतां स्वकथां कृष्णः पुण्यश्रवणकीर्तनः हृदन्तस्थो हि अभद्राणि विधुनोति सुहृत् सताम्। यदा श्रीकृष्णस्य विषये शृण्वन्ति, कथाः पुनः पुनः मनसि आनयन्ति, तर्हि हृदि अन्तस्थः श्रीकृष्णः अभद्राणि विधुनोति, अर्थात् सर्वाणि अशुभानि एवं नाशयति इति। एतत् सर्वं कथं भगवद्भक्तिविशेषस्य फलमिति सूतमहर्षिः दर्शयति। अतएव वासुदेवपरा वेदा, वासुदेवपरा मखाः, वासुदेवपरा योगाः, वासुदेवपराः क्रियाः। अतएव तत्रापि भगवद्गीतासु ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणा हुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना इत्युक्तम्। अतः यत् सर्वं क्रियते तत् सर्वं ब्रह्मैव। अतः अत्रापि मखाः, क्रियाः, वेदाः, योगाः सर्वे अपि वासुदेवात्मकाः इति। वासुदेव परं ज्ञानं, वासुदेव परं तपः, वासुदेव परो धर्मो, वासुदेव परा गतिः इति एवं सर्वम् उक्त्वा पुनः लीलावतारानुरतो देवतिर्यं नरादिषु भावयत्येष सत्वेन। भगवान् सर्वप्राणिषु, लोकभावनः ईश्वरः सर्वप्राणिषु स्वयं स्थित्वा लीला अवतार अनुरतः, लीला अवतारं स्वीकरोति। एतत् ब्रह्मसूत्रेपि वर्तते। द्वितीय अध्यायस्य प्रथमे पादे इति स्मरामि। लोकवत्तु लीला कैवल्यम् इति सूत्रम्। वैषम्य नैर्घृण्येन सापेक्षत्वात् तथा हि दर्शयति इति अपरं सूत्रम्। तर्हि लोकवत्तु लीला कैवल्यम् इत्युक्ते वस्तुतः जगत् सृष्टिः इत्यादिकं सर्वं लीला, तत्तु लोकवत्। यथा राजा स्वयं किमपि अकुर्वाणः केवलं तत्र उपविश्य सर्वमपि कारयति, तथा भगवान् सर्वं कारयति इति तस्य लीला। लीला इति प्रयोजनरहिता काचित् स्वच्छ क्रीडा, स्वेच्छा क्रीडा च। लीला इति का? भगवतः क्रीडा। कीदृशी क्रीडा? प्रयोजनरहिता। प्रयोजनं किं भवति भगवतः? आप्तकामस्य का स्पृहा इति माण्डुक्योपनिषत् कारिका। अतः भगवतः किमपि प्रयोजनं स्वकीयं नास्ति। परकीयं किं? जीवस्य किमपि प्रयोजनम् अस्ति? अस्ति चेत् तस्यैव उद्धारः। अतएव परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे इत्युक्तम्। अतः मम संभवः, मम अवतारः मदर्थं नास्ति। यतः किं वा मया प्राप्तव्यं, परन्तु मदाश्रिताः सात्वताः मद्भक्ताः उद्धृता भवेयुः इति कारणेन अहम् अवतारान् स्वीकरोमि इति उक्तं। तथा तदा भगवान् श्रीकृष्णः जगृहे, जगृहे इत्युक्ते गृहीतवान्। किं गृहीतवान्? पौरुषं रूपं, मनुष्य रूपं स्वीकृतवान् इति अवतारः। वस्तुतः निर्गुणं ब्रह्म इति विष्णुपुराणे भागवते सर्वत्र कथ्यते। निर्गुणं ब्रह्म। तर्हि तन्निर्गुणम् अवतारस्तावत् सगुणः। तर्हि कथम् इत्युक्ते तदेव निर्गुणं ब्रह्म स्वेच्छया मानुषं रूपम् अथवा अन्यद् रूपं स्वीकरोति। यदा स्वीकरोति तदा अवतारः। अवतारस्य व्याख्या भक्तिचन्द्रिका इति शाण्डिल्यसूत्र व्याख्याने एवं कृता, यत् तत् वस्तुतः अवतारस्य रूपं किम् इत्युक्ते स्वेच्छा स्वीकृत रूपम्। यत्र गुणोल्बणता भवति, गुणोल्बणं, गुण उल्बणम् इत्युक्ते गुणाधिक्यं। गुणाः अस्माभिः
तत्र दृष्टाः खलु षाड्गुण्य पूर्णः श्रीकृष्णः इति। षड्गुणाः नाम यथा तत्र उच्यते षण्णां भग इति ईरणा षड्गुणाः भवन्ति। षड्गुणाः यत्र भवन्ति सः भगवान् इति। भग इति षड्गुणाः, भगवान् इति षड्गुणवान्। ते षड्गुणाः अपेक्षिताः, तत्र ते द्रष्टव्याः। ऐश्वर्यं समग्रमिति प्रथमः गुणः। समग्रम् ऐश्वर्यम्, ऐश्वर्यस्य समग्रस्य। द्वितीयः गुणः धर्मः। तृतीयः गुणः यशः। चतुर्थः गुणः श्रीः लक्ष्मीः। पंचमः गुणः ज्ञानम्। ज्ञानमिति पंचमः गुणः। तत् समग्रम् इति प्रत्येकम् अनुसंबध्यते। अतः प्रत्येकं समग्रम्। अन्यथा जीवेपि किंचिन् मात्रया सर्वेपि भवन्ति, परन्तु यत्र समग्रतया भवन्ति सः भगवान्। षष्ठः गुणः वैराग्यम्। सर्वत्र अननुरक्तिः, निरासक्तिः इति। एते षड् गुणाः यत्र भवन्ति सः भगवान्। सः षड्गुण सहितः मानुषं रूपं वा अपरं रूपं स्वीकरोति चेत् अवतारः इति। एवम् अवतारः। ते अवताराः भिन्नरूपाः भवन्ति। यथा आवेशावतारः, स्वरूपावतारः, विभवावतारः, अर्चावतारः, व्यूहावतारः। यतः परशुरामोऽपि अवतारः, धन्वन्तरिरपि अवतारः, व्यासमहर्षिरपि अवतारः, श्रीकृष्णोऽपि अवतारः, श्रीरामोऽपि अवतारः। परन्तु अवतारेषु कश्चन भेदः। कश्चन अवतारः स्वरूपावतारः, कश्चन अवतारः आवेशावतारः यथा परशुरामः, बालाजी तिरुपति बालाजी वेंकटेशः अर्चावतारः इति। एवं अवतारस्य भेदः शास्त्रे कथ्यते। तर्हि सः क्षीरसागरे अंभसि शयानस्य, अंभस्य पारे भुवनस्य मध्ये नाकस्य पृष्ठे महतो महीयान् इति वेदः कथयति। तादृशे अंभसि शयानस्य अर्थात् केवलं सलिलमिव अव्यक्तावस्थायां वर्तमानस्य भगवतः कीदृशस्य योगनिद्रां वितन्वतः। यदा सः योगनिद्रां प्राप्तवान्, अर्थात् योग निद्रा, योगः इति सम्बन्धः, निद्रा इति वस्तुतः तामसी स्थितिः, परन्तु अत्र तामसी इति वक्तुं न शक्यते, केवलम् अव्यक्तावस्था। तदा तस्य नाभितः ब्रह्मा, कः चतुर्मुखः ब्रह्मा उत्पन्नः इति सूतमहर्षि आरम्भं करोति। सृष्टि यतः पुराणमिति सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च इति वयं पश्यामः। अतः सृष्टिः कथनीया। सूतमहर्षिः सृष्टेः आरम्भं करोति। तस्य विराट रूपं जातं। प्रथमं जले शयानः नारायणः। तस्य नारायणस्य नाभिकमलात् चतुर्मुख ब्रह्म उत्पत्तिः। यस्य अवयव संस्थानैः कल्पितः लोक विस्तरः। तस्यैव नारायणस्य अवयव संस्थानैः लोक विस्तरः कल्पितः। एतत् भगवतः विराट रूपम् इति सूतमहर्षिः भगवतः विराट रूपमपि अग्रेपि वर्णयति। पुरुषसूक्तानुसारम् इदानीं विराट रूपं वदति। एतद् ज्ञानचक्षुषा सात्वताः पश्यन्ति इति। वयं न पश्यामः, यतः अस्माकं कर्मचक्षुषा कियत् द्रष्टुं शक्नुमः। एकस्मात् वयसः अनन्तरम् उपनेत्रं विना किमपि द्रष्टुं न शक्नुमः। तर्हि विराट रूपं कथं द्रष्टुं शक्नुयाम? अतः तद् विराट रूपम् अदभ्रचक्षुषा पश्यन्ति, अदो रूपं। तदेव विष्णुसूक्तेऽपि वदन्ति खलु, दिवीव चक्षुराततं पश्यन्ति, दिवीव चक्षुराततम् इति। यदि एवं
आततम् आकाशे आततं चक्षुः अस्ति इव ते पश्यन्ति विराट रूपम् इति। तद् वयं पुरुषसूक्ते पठामः यथा सहस्राक्ष सहस्रपाद स भूमिं विश्रुतो वृत्वा अत्यतिष्ठत् दशांगुलम् इति। तद् विराट रूपं स्वीकृतवान् भगवान्। तदा यस्य एतन् नानावताराणां निधानम् अनेक अवताराणां मूलम् एतद् यत् स्वयं निर्गुणः अव्यक्तः भगवान् स्वेच्छया विराट रूपं प्राप्नोति। अतः सर्वं विष्णुमयं जगत्। यतः नारायणं त्यक्त्वा किमपि नास्ति। नारायण तत्त्वमेव सर्वत्र व्याप्तम्। एकैक अवतारम् इदानीं वर्णयति। स एव प्रथमं देवः कौमारं सर्गमास्थितः चचार दुश्चरं ब्रह्मा ब्रह्मचर्यमखण्डितम्। एवं क्रमेण वराह मत्स्य कूर्म वराह नारसिंह पुनः कपिल, तत् पंचमावतारः कपिलावतारः। षष्ठावतारः इति दत्तः। सप्तमः इति आकूत्यां रुचेर्यज्ञो अभ्यजायत यज्ञः। अष्टमे मेरुदेव्यां नाभेर्जातः उरुक्रमः। एवं एकैक अवतारं कति 24 अवताराः अत्रैव कथ्यन्ते। 24 अवतारेषु एकः भेदः इति यद् पश्यन्तु। नरदेवत्वमापन्नः सुरकार्य चिकीर्षया समुद्र निग्रहादीनि चक्रे वीर्याणि अतः परम् 19 तमे वृष्णिषु प्राप्य जन्मनि रामकृष्णौ इति। तर्हि 19 इति अयम् अवतारः। रामः 19 श्रीकृष्णः। वदन्ति अन्ये सर्वेपि अवताराः एते च अंशकलाः। अंशी भगवान्, अंशः अवतारः इति एकः सिद्धान्तः। परन्तु तथा भेदः दर्शयितुं न शक्यते। यथा शतस्य एकः अंशः 10 इति वदति, तथा भगवतः अंशः नास्ति। सः निष्कलः निरञ्जनः। अतः तस्य भेदः न भवति। परन्तु तस्यैव एकं रूपम् इति वक्तुम् अंशः इति। एते च अंशकलाः पुंसः। कृष्णस्तु भगवान् स्वयं। तत्र तेषु सर्वेष्वपि अवतारेषु भेदः इयान् यत् सर्वेपि अवताराः अंशकलाः परमपुरुषस्य। श्रीकृष्णः सः अंशः नास्ति, सः साक्षात् भगवान् इति। एतद् रूपं भगवतः अरूपस्य चिदात्मनः चैतन्यरूपस्य रूपरहितस्य तस्य भगवतः एतद् रूपम्। अरे अरूपवत् इति वदति, अर्थात् रूपरहितं वदति, रूपमपि वदति। परन्तु एतद् रूपं माया गुणैर्विरचितं महदादिभिः आत्मनि। अत्र सम्पूर्णं दर्शनमागतम्। भगवान् नारायणः रूपरहितः। तर्हि कथम् एतत् सर्वं जगत् रचयति इत्युक्ते माया गुणैर्विरचितं। कुत्र? आत्मनि। आत्मन्येव स्वकीयैः अर्थात् माया गुणैः एतत् सर्वं जगत् विरचितं। तस्यैव रचना इयं। तत्र उपादानकारणं किं निमित्तकारणम् इति दर्शने बहु चर्चा कृता। माया उपादानकारणम्, ईश्वरः निमित्तकारणम् इत्यपि दृश्यते। माया गुणैर्विरचितं कथं? यथा नभसि मेघौघः। आकाशे मेघाः एवम् आगच्छन्ति, पुनः विलीयन्ते तत्रैव। यथा वा रेणुर्वा पार्थिवः अनिले आकाशे वायौ एवं आगच्छति पुनः गच्छति। एवं द्रष्टरि दृश्यत्वम् आरोपितं कैः? अबुद्धिभिः इति वदति। अर्थात् बुद्धिहीनैः द्रष्टरि, यः द्रष्टा अस्ति आत्मा, तत्र दृश्यत्वम् आरोपितं। वदन्ति हाँ एवं दृश्यते। अरे
परमात्मा नारायणः श्रीकृष्णरूपेण बहिर्दृश्यते इति केवलं भावयन्ति, मनुष्यरूपं पश्यन्ति। अतएव तत्र भगवद्गीतास्वपि मां मानुषं मन्यन्ते इति वदति खलु, तथा केवलं बुद्धिरहिताः तथा मन्यन्ते, यतः सः द्रष्टा, यः द्रष्टा सः कदापि दृश्यं न भवति। विज्ञातारम् अरे केन वा विजानीयात् इति उपनिषत्। एतद् सर्वम् एतस्य लीलामात्रम् इति सूतमहर्षिः उक्त्वा इदं भागवतं नाम पुराणं ब्रह्मसंहितम् उत्तमश्लोकचरितं चकार भगवान् ऋषिः वेदव्यास महर्षिः इदम् उत्तमं भागवतं नाम पुराणं ब्रह्मसंहितं कृतवान्। एतत् जगतः निःश्रेयसाय मंगलाय एतत् कृतवान्। तदिदं ग्राहयामास। पुनः तत् कृत्वा किं कृतवान्? आत्मवतां नरं सुतं ग्राहयामास। पुनः शुकमहर्षिं बोधितवान्। सर्ववेद इतिहासानां सारं सारं समुद्धृतं सतु संश्रावयामास। तर्हि सर्ववेद इतिहास पुराणानां सारं संगृह्य शुकः परीक्षिन् महाराजं श्रावितवान्। प्रायोपविष्टं गंगायां परीतं परमर्षिभिः तत्र कीर्तयतो विप्रा विप्रशेर्भूरि तेजसः। यदा शुकमहर्षिः नद्याः गंगा नदी तीरे उपविष्टं परीक्षिन् महाराजं प्रति गतः, तत्र परीक्षिन् महाराजः स्वयमेव सर्वैः मुनिभिः परमर्षिभिः परीतः उपविष्टः आसीत्। तत्र ते सर्वेपि भगवतः कीर्तनं कुर्वन्तः आसन्। अहं च अध्यगमं तत्र निविष्टः तदनुग्रहात् अहं तत्र गतः इति सूतमहर्षिः वदति। अनन्तरं तत्र उपविष्टः तदा सोऽहं व श्रावयिष्यामि यथाधीतं यथामति कृष्णे स्वधाम उपगते धर्मज्ञानादिभिः सह कलौ नष्टदृशामेष पुराणार्को अधुना उदितः इति सूतमहर्षिः वदति। इदानीं शौनकादि महर्षयः अहं वः श्रावयिष्यामि, युष्मान् अहं श्रावयिष्यामि। यत् मया गंगातीरे शुकमहर्षिणा उक्तं श्रुतं, शुकमहर्षिणा उच्यमानं यन्मया श्रुतं तत् इदानीम् अहं श्रावयिष्यामि। यथा अधीतं यथा मति अहं श्रावयिष्यामि इति कः वदति? सूतमहर्षिर्वदति। कृष्णे स्वधाम उपगते धर्मज्ञानादिभिः सह श्रीकृष्ण निर्याणं जातम् अन्ते तद् उच्यते। कलौ नष्टदृशाम् एषः। तर्हि श्रीकृष्णस्य निर्याण अनन्तरं सर्वेषामपि जीवानां दृष्टिः गता नष्टदृशाम् एषां। तर्हि दृष्टिर्नास्ति। तदा तेषां तमः नाशयित्वा पुराण अर्कः अधुना उदितः। भागवत रूपः पुराण आदित्यः पुराण भास्करः अधुना उदितः, तदहं सर्वं श्रावयिष्यामि इति उक्तवान्। इदानीं अग्रे तत्र शुकमहर्षिः तं वदति, तत्र सूतमहर्षिः गतः, सूतमहर्षिः सर्वं श्रुतवान्, सः शौनकादि महर्षीन् वदति। पुनः मध्ये संवादाः आगच्छन्ति। कथमिति? क्वचित् परीक्षिन् महाराजः शुकमहर्षिः द्वयोः संवादः, क्वचित् उद्धवस्य मैत्रेयस्य, क्वचित् शौनकस्य व्यासमहर्षेः संवादः उपसंवादः इति संवादात्मकम् इदं पुराणम्। अत्र व्यासः वदति इति ब्रुवाणं संस्तूय मुनीनां दीर्घसत्रिणां वृद्धः कुलपतिः सूतं बहुरुचः शौनकः अब्रवीत् इति। तर्हि यदा सूतमहर्षिः उक्तवान् अहं श्रावयिष्यामि भागवतं, तदा शौनकः अर्थात् सीनियर स्टूडेंट ज्येष्ठः छात्रः सः पृष्टवान्, सूत महाभाग वदनो वदतां वर कथां भागवतीं पुण्यां यदाह भगवान् शुकः इति। वस्तुतः शौनकः पृष्टवान् सूतमहर्षिं यत् शुकमहर्षिः कथितवान् तां
भागवतीं पुण्यां कथां श्रावय। कस्मिन् युगे प्रवृत्ता इयं कथा, कस्मिन् स्थाने, केन हेतुना, किमर्थं कृष्णः एवं जन्म प्राप्तवान् अथवा अवतारं प्राप्तवान्। पुनः व्यासस्य पुत्रः महायोगी समदृङ् निर्विकल्पकः एकान्तमतिः उन्निद्रः गूढः मूढैव उपेयते कथम आलक्षितः पौरैः। शुकमहर्षि विषये पृच्छति, एतादृशः व्यासमहर्षेः पुत्रः शुकमहर्षिः कथं तत्र आसीत्, सः कथं परीक्षिन् महाराजस्य तं प्रदेशं प्राप्तः, एतत् सर्वं वद। अनन्तरं किमर्थं परीक्षित् महाराजः तत्र प्रायोपवेशार्थम् उपविष्टः, तेन किं पापम् आचरितम् इति कः पृच्छति? शौनकमहर्षि पृच्छति। तदा सूतः वदति, द्वापरे समनुप्राप्ते इति कस्मिन् काले इति उक्तं खलु? द्वापरयुगे। द्वापरे समनुप्राप्ते तृतीये युगविपर्यये जातः पराशरात् योगी वासव्यां कलया हरेः। व्यासमहर्षिः सत्यवती पराशर महर्षि पुत्ररूपेण जातः। एषा कथा महाभारतस्य आदिपर्वणि विद्यते। कथं पराशर महर्षिः सत्यवतीतः व्यासम् अजीजनत् इति। वस्तुतः सः केवलम् उपस्पृश्य तां स्पृष्टवान्, ततः पुत्रः जातः। पंचधा पुत्राः जायन्ते इति संप्रदायः, तत्र स्पर्शतः इति। मैथुनमिति बहु हीनं, केवलं साधारण जनानाम्, अन्यथा तु देवानाम् इति। तर्हि स्पर्शतः व्यासं जनितवान्। व्यासमहर्षिः जातमात्रे एव अत्यंत वैराग्य संपन्नः तपः कर्तुं गतवान्। पुनः सः यदा सत्यवती स्मरणं कृतवती तदा आगतः। तावत्पर्यन्तं सः तप एव कुर्वन् आसन्। अत्यंत तपस्वी, अत्यंत प्रभावी व्यासमहर्षिः भगवान् इति तादृशः। सः द्वापरे समनुप्राप्ते, द्वापरयुगे जातः इति स्पष्टं। पराशर महर्षेः पुत्रः सः। पुनः सत्यवती पुत्रौ अपरौ अपि भवतः। वयं तां कथां महाभारतः जानीमः, महाभारतात्। तर्हि सः व्यासमहर्षिः चिन्तितवान् यत् अस्तु, अहं वेदानां विभजनं कृतवान्, मम नाम वेदव्यासः, परन्तु एते वेदाः त्रयी न श्रुतिगोचरा। सर्वे वेदान् जानन्ति इति नास्ति खलु। स्त्री शूद्र द्विजबन्धूनां त्रयी न श्रुतिगोचरा इति चतुर्थ अध्याये आगच्छति। यत् स्त्रियः शूद्राः द्विजबान्धवाः एते सर्वेपि वेदं साक्षात् न जानन्ति, तर्हि ते वञ्चिता भवेयुः, वेदार्थेन वञ्चिता भवेयुः। तेपि यथा कल्याणं प्राप्नुयुः तथा किमपि मया कर्तव्यम्। यतः ते धर्मं न जानीयुश्चेत् कथं वा तेषां हितं भवेत् इति भारतम् आख्यानं कृपया मुनिना कृतम्। एवं व्यासमहर्षिः करुणया सर्वेषां हितकामनया महाभारतमिति प्रथमम् आख्यानं कृतवान्। अत्र पंचमो वेदः इति वेदार्थः उपनिबद्धः। एवं प्रवृत्तस्य सदा भूतानां श्रेयसि, एवं सः सदा सर्वेषां प्राणिनां श्रेयसि प्रवृत्तः। परन्तु कदाचित् तस्य मनसि एवम् आगतम्, अरे अहं वेदान् अधीतवान्, अग्नीन् हुतवान्, गुरून् प्रसादितवान्, परन्तु तस्य कश्चन वितर्कः एवं जातः, मानिता निर्व्यलीकेन गृहीतं च अनुशासनं। मया सर्वमपि अनुशासनं प्राप्तं। भारत व्यपदेशेन हि आम्नायार्थः प्रदर्शितः। भारत रूपेण मया वेदार्थः उपदर्शितः, तथापि बत मे दैन्यम्। अहो, मम इदानीमपि दैन्यमस्ति, मम इदानीमपि दुःखमस्ति। अरे असंपन्न इव आभाति।
मम किं वा भागवता धर्मा न प्रायेण निरूपिताः इति व्यासमहर्षिः शोकाकुलः उपविशति। अरे अहं सर्वं कृतवान्, परन्तु भागवत धर्मान् सम्यक् न निरूपितवान्। किं वा भागवता धर्मा न प्रायेण निरूपिताः प्रियाः परमहंसानां तयेव हि अच्युतप्रियाः। भागवत धर्माः परमहंसप्रियाः तयेव अच्युतप्रियाः। तान् धर्मान् अहं न निरूपितवान् किम्? तर्हि अरे किं कुर्यां, मम किमर्थम् एवं शोकः इति भगवान् वेदव्यासः शोकपरीतमानसः नद्याः तीरे उपविशति। तदा नारदमहर्षिः तत्र आगच्छति। सः नारदमहर्षिः एतत् ज्ञात्वा वदति, भवता अनुदितप्रायं यतो भगवतो अमलं येनैव असौ न तुष्येत्तु मन्ये तद्दर्शनं खिलम्। वदति भवता भागवत धर्माः पूर्णरूपेण न कथिताः, भगवद रूपं भगवच्चरितं भगवत् कर्म इत्यादि पूर्णरूपेण न दर्शितम्। तर्हि एतदेव तव दुःखकारणम् इति नारदमहर्षिः उक्त्वा इदानीं भगवतः लीलाः वर्णय इति आदिशति। तर्हि भागवतस्य आरम्भः कथमित्युक्ते व्यासमहर्षेः निर्वेदः, नारदमहर्षेः प्राप्तिः, नारदमहर्षेः उपदेशः, ततः व्यासमहर्षिद्वारा भागवतस्य निर्माणम् इति। तर्हि प्रथमं नारदः सम्यक् जानाति भागवतं। नारदः कुतः प्राप्तवान्? ब्रह्मणः सकाशात् प्राप्तवान्। ब्रह्म कुतः प्राप्तवान्? नारायणस्य सकाशात् प्राप्तवान्। नारायणः कुतः प्राप्तवान्? तस्य ऑटोबायोग्राफी सः स्वयं रचितवान्। एवं एतत् भागवतं प्राप्तम् इति। तर्हि व्यासमहर्षिः तत् ज्ञात्वा तत् पृच्छति नारदमहर्षिं, भवान् कथं एवम् आगतः? भवतः एतत् जन्म कथं? तर्हि तन्मध्ये नारदमहर्षिः स्वकीयमपि जन्म कथयति। वदति, अहं पूर्वम् एकदास्याः पुत्रः आसम्। मम माता सर्वत्र परिचरणं कुर्वती आसीत्। कदाचित् अहम् अन्यत्र गतः, तदा मम माता मृता। अहं महता दुःखेन अन्यत्र गतः, परन्तु मम कुत्रापि निर्वृत्तिर्नाभवत्। अहम् एवं कुत्रचित् उपविष्टः, इदानीम् अहं नारायणस्य दर्शनं प्राप्नोमि इति उपविष्टः, परन्तु भगवान् मां नारायणः उक्तवान्, किमुक्तवान्? हन्त अस्मिन् जन्मनि भवान् मा द्रष्टुमिहार्हति, मां द्रष्टुं भवान् नार्हति इति नारायणः माम् उक्तवान्। अविपक्व कषायाणां दुर्दर्शोऽहं कुयोगिनाम् इति सुभाषितम्। वदति नारायणः, कुयोगिनाम् अर्थात ये योगं कुर्वन्ति परन्तु सम्यक् योगं न प्राप्तवन्तः, कुयोगिनः। अविपक्व कषायाः, तेषां मनसि मालिन्यम् इतोपि अस्ति, तेषाम् अहं दुर्दर्शः। अविपक्व कषायाणां दुर्दर्शोऽहं कुयोगिनाम् इति भगवान् उक्त्वा पुनः भवान् जन्म स्वीकरोतु इति वदति। तदा नारदः अपरस्मिन् जन्मदि नारदरूपेण आगत्य भगवत् भक्तिं प्राप्नोति, भगवत् दर्शनं प्राप्नोति इति। अतः सः वदति, यः कश्चन भगवतः नारायणस्य चरित्रं वर्णयति शृणोति, तदा प्रगायतः स्ववीर्याणि तीर्थपादः प्रियश्रवाः आहूत इव शीघ्रं दर्शनं याति चेतसि। यः भक्त्या मधुरया भक्त्या भगवन्तम् आह्वयति, तर्हि आहूत इव, अरे मां शब्देन आह्वयति अयं भक्तः इव धावित्वा आगत्य हृदये उपविशति भगवान् इति नारदः वदति। तर्हि अन्यैः उपायैः यत्किञ्चित् प्राप्यते तत्सर्वं भगवद्भक्त्या एव प्राप्यते इति भगवद्भक्तिमाहात्म्यं बोधयितुम् इदम् आविर्भूतं भागवतपुराणम् इति नारदः व्यासमहर्षिम् उक्त्वा सः कथञ्चित् गच्छति, ततः गच्छति। तदनन्तरं व्यासमहर्षिः सम्यक् ध्यात्वा इदं भागवतं रचयति इति एवं। तदा
प्रथमस्कन्धस्य अन्ते एवं कथं नारदमहर्षेः उपदेशात् व्यासमहर्षिः एतत् प्राप्तवान् इत्युक्त्वा इदानीं परीक्षित् महाराजः कस्याम् अवस्थायाम् आसीत्, तस्मै किमर्थं शुकः भागवतम् उपदिष्टवान् इति कथां वदति। वयं जानीमः यत् कुरुक्षेत्रयुद्धानन्तरं वस्तुतः पाण्डुकुमारापि मृताः, उपपाण्डवाः आसन्। तदा सर्वेपि श्रान्ताः स्वस्व नीडेषु आसन्। तदा अश्वत्थामा अतीव क्रुद्धः पाण्डवानां नाशनं कर्तुं, पाण्डवकुलनाशनं कर्तुं कृतवर्मा इत्यादिभिः सह गत्वा रात्रौ उपपाण्डवान् हन्ति, मारयति। तद् ज्ञात्वा सर्वे क्रुद्धा भवन्ति। अनन्तरम् अश्वत्थामानं गृह्णन्ति। तदा तस्य वधोद्युक्ता भवन्ति। परन्तु तदा द्रौपदी वदति, अयं गुरुपुत्रः ब्राह्मणः न हन्तव्यः, परन्तु तस्य अपमाननं कर्तुं शक्यमिति। तदा तस्य चूडामणिः अपाह्रियते इत्यादि वयं जानीमः। तदा अश्वत्थामा अपमानितः गत्वा ब्रह्मास्त्रं प्राप्नोति। तस्य ब्रह्मास्त्रस्य प्रयोगं कर्तुं सः इच्छति। सः किं करोति? पाण्डवकुलनाशो भवतु इति ब्रह्मास्त्रं त्यजति। तदस्त्रम् अभिमन्यु पत्न्याः उत्तरायाः गर्भे वर्तमानं शिशुं मारयति। तदा पाण्डवाः अश्वमेधयागस्य कृते ऐश्वर्यं प्राप्तुं, सम्पदम् आनेतुं हिमालयान् गच्छन्ति, गृहे न भवन्ति। कृष्णः द्वारकातः आगच्छति सर्वबान्धवैः। तदा धृतराष्ट्रः, विदुरः इत्यादयः श्रीकृष्णम् आह्वयन्ति, उपविशन्ति। इदानीम् उत्तरा प्रसूतिः, उत्तरायाः प्रसवकालः इति सर्वे जानन्ति। तदा उद्घोष्यते, उत्तरायाः सुतो जातः। सर्वे आनन्दम् अनुभवन्ति। द्वितीयक्षणे रोदनम्, उच्चैः रोदनं श्रूयते। अरे किं जातं? तर्हि वदन्ति स पुत्रः मृतः। तर्हि कुन्ती, गान्धारी इति एताः स्त्रियः श्रीकृष्णं प्रति गच्छन्ति, वदन्ति च, हे कृष्ण, त्वम् उक्तवान् पूर्वं यत् पाण्डवकुलम् अहं रक्षिष्यामि इति, परन्तु इदानीं यः कश्चन शिशुः सः मृतः। तर्हि तव वचनम् असत्यं जातं। तदा श्रीकृष्णः उत्तरायाः प्रसूति गृहं प्रति गच्छति। तदा सर्वे वदन्ति, आगतो मधुसूदनः इति। श्रीकृष्णः आगतः। तर्हि सः गच्छन् पश्यति, सर्वेपि तत्र उपविष्टाः। तान् पृच्छति, सर्वं कुशलं? सर्वे चिन्तयन्ति, अरे अन्तः तत्र उत्तरासुतः मृतः, सर्वं शोकमयम् अस्ति, एषः पृच्छति सर्वं कुशलं? सः मन्दहासं कुर्वन् अन्तः गच्छति। तर्हि उत्तरा वस्तुतः गतस्पृहा इव, सा रोदनं कुर्वती वदति, एतत् किं जातं? मम पुत्रः मृतः, तव वचनम् असत्यं जातं। तर्हि सः हसित्वा सः वदति, अस्तु, इदानीं ब्रह्मास्त्रस्य प्रभावो गतः, इदानीं सः जीविष्यति। तदा सः शिशुः जीवितो भवति। सर्वे तत्र श्रीकृष्णस्य स्तुतिं कुर्वन्ति इति एषा कथा महाभारते अस्ति। किञ्चित् अत्रापि अस्ति। तर्हि सर्वे स्तुवन्ति। कुन्ती कृत कृष्णस्तुतिः इति अत्र प्रसिद्धा स्तुतिः। तदनन्तरम् इदानीं सः शिशुः जातः, नामकरणं कर्तव्यं। तर्हि परीक्षीणे कुले जातः इति वदति। उत्तरायां कुले परीक्षीणे जातः, अतः एतस्य नाम परीक्षित् इति कुर्मः इति तस्य नाम्नः एकं रहस्यम् अन्यत्र दत्तम्, अग्रे आगमिष्यति। तत् परीक्षीणे कुलो जातः इति। एतद् अश्वमेधपर्वण्यपि वर्तते महाभारते। एतदेव यत् परीक्षीणे कुलो जातः तस्मात् परीक्षिदिति। परन्तु अन्यदपि अन्यः अपि अर्थः अस्ति। परितः ईक्षितवान् इति परीक्षिदिति। किमीक्षितवान्? गर्भे एव सः श्रीकृष्णस्य, श्रीमन्नारायणस्य सुदर्शनचक्रं चतुर्भुज स्वरूपं दृष्टवान् इति। स एकः अत्यन्त भाग्यवान्,
यत् श्रीमन्नारायणस्य पूर्णं रूपमेव दृष्टवान्। कदा? गर्भे। अतः परितः ईक्षितवान्। गर्भं रक्षन्तं चतुर्भुजयुतं श्रीमन्नारायणं दृष्टवान्। अतः परीक्षित् इति तस्य नामकरणमिति भिन्न भिन्न अर्थः। परीक्षित् जातः। अनन्तरं युद्धानन्तरं 35 वर्षाणि धर्मराजः राज्यं कृतवान्। 36तमे वर्षे अपशकुनानि जातानि। पुण्याहवाचनं कुर्वन्ति, बहिः कश्चन किमपि आक्रोशं करोति इव श्रूयते, बहिर्गच्छन् चेत् कोऽपि न दृश्यते। तदा गर्दभ रावाः श्रूयन्ते, खररावाः, सर्वत्र मूषकाः दृश्यन्ते गृहे, सर्वम् अपशकुनम्। तर्हि युधिष्ठिरः चिन्तितो भवति, व्यासमहर्षिं पृच्छति, किं जातमिदं, किं भवेत्? तर्हि सः वदति, अन्तकालः समासन्नः इति। तर्हि तत्र तदेव जायते। द्वारकायां सर्वे यादवाः भवन्ति। तदा वृथा तेषां मनसि कश्चन विचारः आगच्छति। यदा नारदादयः तत्र गच्छन्ति तर्हि श्रीकृष्णस्य पुत्रं जाम्बवती सुतं साम्ब नामकं स्त्रीवेषधारिणं कृत्वा ते नयन्ति। पृच्छन्ति, अस्याः कः भवेत्, किम् अपत्यं भवेत्? तर्हि मुनयः तत् ज्ञात्वा कोपेन वदन्ति, अस्याः पुत्रः मुसलः भविष्यति, सः यादवकुलं नाशयति इति। परन्तु ते भयेन तद् गोपयन्ति। तदनन्तरं साम्बस्य गर्भात् एका मुसलमेव जायते। तदनन्तरं तत्ते दग्ध्वा जले क्षिपन्ति। ततः एकं शल्यं जायते। तदनन्तरम् एतत् सर्वं ज्ञात्वा श्रीकृष्णः वदति, इदानीं द्वारकायां मा तिष्ठन्तु, प्रभासतीर्थं गच्छन्तु, तत् सोमनाथ तत्र गुजरात् कठियावाड् तत्र गच्छन्तु इति। सर्वे निर्गच्छन्ति। परन्तु सः वदति, भवद्भिः मद्यं न पातव्यं, मद्यपानं न कर्तव्यं, यतः तेन कलहः भवति। परन्तु ते सर्वं विस्मृत्य तत्र सात्यकिः, कृतवर्मा, साम्बः, प्रद्युम्नः, अनिरुद्धः सर्वे भवन्ति। ते सर्वे सम्यक् मद्यपानं कृत्वा तत्र परस्परं कलहं कुर्वन्ति। अरे, उपपाण्डवानां निद्राणानां वधे त्वम् आसीः, त्वया एतत् कृतम् इति परस्पर कलहं कृत्वा मारयितुम् आरभन्ते। तदा प्रथमं साम्बः एवं कृतवर्मनं मारयति, तदनन्तरं सात्यकिं मारयति, अपरे साम्बं मारयन्ति, प्रद्युम्नोऽपि म्रियते, अनिरुद्धः म्रियते, सर्वे तत्र म्रियन्ते। एवं यादवानां नाशनं भवति तत्र। तद् ज्ञात्वा बलरामः त्यक्त्वा गच्छति, श्रीकृष्णः त्यक्त्वा गच्छति। एकस्मिन् वने द्वावपि पृथक् पृथक् उपविशतः प्रथमं बलरामः शरीरं त्यजति, तदनन्तरं श्रीकृष्णोऽपि त्यजति, तदनन्तरम् अत्र वसुदेवः अपि शरीरं त्यजति, तदनन्तरं सर्वाः पत्न्यः सहगमनं कुर्वन्ति। केवलं रुक्मिण्यादयः न कुर्वन्ति, सत्यभामा इत्यादयः कुर्वन्ति। तदनन्तरम् इदानीं राजा परीक्षित् इति राजा, तदा परीक्षित् महाराजः भवति। तत्र व्रजः भवति, अत्र परीक्षित् भवति। तर्हि परीक्षित् महाराजः राज्यं सम्यक् करोति। तस्मिन् काले तस्य मृगयुः इति मृगया विनोदः। वस्तुतः तदपि कलिस्थानं, कलिस्थानानि 4, तत्र मृगया इति एकं स्थानं, स्त्री द्यूतं मद्यपानमिति 3 तर्हि मृगया रक्तः परीक्षित् महाराजः अरण्यं गच्छति। तत्र मृगयां कृत्वा प्रत्यागमनसमये अत्यन्तं श्रान्तः पिपासितश्च एकम् आश्रमं पश्यति, तत्र गच्छति। तत्र शमीक महर्षिः ध्यानमग्नः उपविष्टः भवति। तस्य पुत्रः शृङ्गः अन्यत्र गतः भवति। तदा पृच्छति महर्षिं, जलं देहि इति। सः ध्यानमग्नः न शृणोति। तदा परीक्षित् कोपेन एकं मृतं सर्पं तस्य अंके निचिक्षेप इति भागवते। सर्वे वदन्ति तस्य गले स्थापितवान् इति, परन्तु वस्तुतः तस्य अंके स्थापितवान्। तदा महर्षिः किमपि न जानाति, सः तदैव ध्यानमग्नो भवति पूर्ववत्। परन्तु परीक्षित् महाराजः एवम् उक्त्वा ततः गच्छति।
तदनन्तरम् एषः शृङ्ग इति अस्ति खलु पुत्रः, शमीकस्य पुत्रः, सः प्रत्यागच्छति आश्रमं। तदा स्वपितरं पश्यति। पितुः अङ्के मृतसर्पः, त्वचं निचिक्षेप इत्यपि लिखति तत्र। तर्हि वस्तुतः सर्पः नास्ति, सर्पत्वक् इत्यपि कथं वा भवतु। तत्र सः पश्यति, अरे मम पितुः अङ्के एवं कः स्थापितवान् इति सः कुपितो भवति। क्रुद्धो भूत्वा सः वदति, यः कश्चन एवं कृतवान् स्यात् सः सप्तमे अहनि सर्पेण धक्ष्यते इति। अर्थात् तस्य सर्पेण दशनं भूत्वा मृतिर्भविष्यति इति मुनिकुमारकः तथा शपति। एवं वयं प्रथमे स्कन्धे पश्यामः, महाराजः परीक्षित् एवं शप्तः मुनिकुमारक शापेन सः 7 दिनानां आयुः प्राप्नोति। तदा सः अत्यंत, वस्तुतः सः न जानाति, सः तावत् स्वराज्यं गतः। अन्ये मुनिकुमारकाः किञ्चित् समयानन्तरं शमीक महर्षिं वदन्ति यत् एवं जातं, भवान् ध्यानमग्नः आसीत्, तस्मिन् समये एवं परीक्षिन् महाराजेन कृतं, तदा एवं भवतः पुत्रेण एवं शापः दत्तः। तत् ज्ञात्वा सः महामुनिः अत्यन्तं खिन्नः भवति। वदति, अरे पुत्र, त्वया एतत् किं कृतं? यतः महाराजः इति अस्माकं सुरक्षा स्थानं, महाराजः इति आर्मी, यदि सः रक्षितः वयं सर्वे रक्षिताः, वयं धर्मम् आचरामः, तपः कुर्मः। यदि स एव नाशितः तर्हि अस्माकं रक्षकः को वा भवेत्? तर्हि इतरे सर्वे आक्रम्य अस्माकं धर्मं नाशयन्ति, एतत् अयोग्यम् आचरितं त्वया इत्युक्त्वा गत्वा किमपि कुरु इति पुत्रं वदति। सः गत्वा वदति, परीक्षिन् महाराजः शापवृत्तान्तं ज्ञात्वा अत्यन्तं खिन्नो भवति, परन्तु तस्य उपायः नास्ति इत्यपि। अतः सः एवं निर्वेदं प्राप्य नदीतीरे, गंगा नदीतीरे उपविश्य प्रायोपवेशं कर्तुम्, अर्थात् स्वयमेव शरीरं त्यक्तुम् उद्युक्तो भवति। तदा आश्चर्यं नाम तस्य वस्तुतः पुण्यं यत् तस्मिन् समये एषः शुकमहर्षिः अलक्षलिङ्गः, निजलाभतुष्टः, वृतश्च बालैरवधूतवेषः। वस्तुतः सः अवधूतः शुकमहर्षिः। तत्र आगमत् भगवान् व्यासपुत्रो यदृच्छया गाम् अटमानो अनपेक्षः। वस्तुतः सः सर्वत्र भ्रमति, कुत्रापि अपेक्षा नास्ति। तादृशः शुकमहर्षिः केवलं यदृच्छया तत्र आगच्छति। सः तदा 16 वर्षीयः, सुकुमार पाद कर उरु बाहु अंस कपोल गात्रम्, अत्यन्तं सुकुमार शरीरः, चारु आयत अक्ष उन्नस तुल्य कर्ण सुभ्रु आसनं, कंबु सुजात कंठम, निगूढ़ जत्रुम, पृथुतुंग वक्षसम, आवर्त नाभिम, वलिवल्गु उदरम, दिगंबरम दत्त, दिगंबर दत्त रूपम शुक महर्षिम, वक्र विकीर्ण केशम कुंतलालक, प्रलंब बाहुम श्यामम, सदापि स्त्रीणां मनोज्ञं तु रुचिरं स्मयेन, मंदहासेन अत्यंतं सुंदरः सः। तं दृष्ट्वा सर्वे मुनयः, एकं बालकं दृष्ट्वा सर्वे मुनयः आसनात् मुनयः स्वासनेभ्यः उत्थिताः आदरेण। ते तम् आहूय प्रशान्तम् आसीनम् अकुण्ठ मेधसं मुनिं नृपो भागवतो अभ्युपेत्य प्रणम्य मूर्धना अभिहितांजलि। कः? राजा अंजलिं बद्ध्वा आदरेण तं वदति, अरे भवादृशाः सन्तः स्वयं तीर्थानि तीर्थीकुर्वन्ति, यत्र गच्छन्ति सन्तः तीर्थानि तीर्थी भवन्ति, तादृशः भवान् अतिथिरूपेण अत्र समागतः।
भवादृशानां संस्मरणात् पुंसां गृहाः शुद्ध्यन्ति किं पुनर्दर्शन स्पर्शन पादशौच आसनादिभिः तव सान्निध्यात् मम जीवनं धन्यं जातं मम पातकानि नष्टानि। अनन्तरं वदति अतः पृच्छामि संसिद्धिं योगिनां परमं गुरुं यत् श्रोतव्यम् अथो जप्यं यत् कर्तव्यं नृभिः। वस्तुतः पश्यतु, परीक्षिन् महाराजः जीवनस्य अन्तिमे क्षणे इतः परं केवलं 7 दिनानि इति ज्ञात्वा तदा वदति पुरुषेण कीदृशः जपः कर्तव्यः, कीदृशं कर्म कर्तव्यं, किं श्रवणं कर्तव्यं, स्मर्तव्यं भजनीयं वा, कस्य स्मरणं कर्तव्यं, कस्य भजनं कर्तव्यं, ब्रूहि यत् वा विपर्ययम्, तत्सर्वं वद। अनन्तरं यद् वस्तुतः एतत् सर्वं न कर्तव्यं तदपि वद। तदा शुकमहर्षिः महत्या करुणया प्रत्यभाषत धर्मज्ञो भगवान् बादरायणिः इति। शुकमहर्षिः तदा परीक्षिन् महाराजं यत् श्रोतव्यं यत् जप्तव्यं यद् आचरितव्यं तत्सर्वम् उक्तवान् इति प्रथमस्कन्धान्ते उच्यते। तर्हि शुकमहर्षेः आगमनपर्यन्तं, तदनन्तरं महाराजस्य प्रश्नः, तदा शुकमहर्षेः एवं भागवत आरम्भः इति कः वदति? एकैकं सूतमहर्षिः शौनकं वदति। तत्पूर्वं व्यासमहर्षि नारदः व्यासमहर्षिम् उक्तवान् एवमेवं पृष्ठतः इति। एतावदद्य कृत्वा स्थापयामः। 8:30 अभवत्। इदानीं नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणः परं ब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। अस्मद्गुरुभ्यो नमः। हरिः ओम्।